शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यं दिव्यं तव सौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मेडमितः द्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मं धृणे पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यं दिव्यं तव सौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मेडमितः द्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मं धृणे पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यं दिव्यं तव सौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मेडमितः द्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मं धृणे पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यं दिव्यं तव सौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मेडमितः द्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मं धृणे पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यं दिव्यं तव सौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मेडमितः द्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मं धृणे पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यं दिव्यं तव सौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु
ललाटं मेडमितः द्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मं धृणे पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यं दिव्यं तव सौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मेडमितः द्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मं धृणे पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यं दिव्यं तव सौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मेडमितः द्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मं धृणे पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यं दिव्यं तव सौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मेडमितः द्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मं धृणे पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यं दिव्यं तव सौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मेडमितः द्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मं धृणे पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यं दिव्यं तव सौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मेडमितः द्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मं धृणे पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः
शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यं दिव्यं तव सौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे डमितः द्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मं धृणे पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यं दिव्यं तव सौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे डमितः द्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मं धृणे पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यं दिव्यं तव सौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे डमितः द्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मं धृणे पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यं दिव्यं तव सौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे डमितः द्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मं धृणे पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यं दिव्यं तव सौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे डमितः द्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मं धृणे पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यं दिव्यं तव सौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु
ललाटं मेडमितः द्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मं धृणे पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यं दिव्यं तव सौभाग्यदायकम् देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मेडमितः द्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मं धृणे पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यं दिव्यं तव सौभाग्यदायकम् देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मेडमितः द्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मं धृणे पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यं दिव्यं तव सौभाग्यदायकम् देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मेडमितः द्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मं धृणे पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यं दिव्यं तव सौभाग्यदायकम् देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मेडमितः द्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मं धृणे पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यं दिव्यं तव सौभाग्यदायकम् देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मेडमितः द्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मं धृणे पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः
शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यं दिव्यं तव सौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे डमितः द्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मं धृणे पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यं दिव्यं तव सौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे डमितः द्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मं धृणे पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यं दिव्यं तव सौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे डमितः द्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मं धृणे पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यं दिव्यं तव सौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे डमितः द्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मं धृणे पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यं दिव्यं तव सौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे डमितः द्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मं धृणे पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यं दिव्यं तव सौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत्
शिरो मे भास्करः पातु ललाटं मे डमितः द्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मं धृणे पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यं दिव्यं तव सौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे डमितः द्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मं धृणे पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यं दिव्यं तव सौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे डमितः द्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मं धृणे पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यं दिव्यं तव सौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे डमितः द्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मं धृणे पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यं दिव्यं तव सौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे डमितः द्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मं धृणे पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यं दिव्यं तव सौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे डमितः द्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मं धृणे पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः
शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यं दिव्यं तव सौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे डमितः द्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मं धृणे पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यं दिव्यं तव सौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे डमितः द्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मं धृणे पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यं दिव्यं तव सौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे डमितः द्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मं धृणे पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यं दिव्यं तव सौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे डमितः द्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मं धृणे पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यं दिव्यं तव सौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे डमितः द्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मं धृणे पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यं दिव्यं तव सौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु
ललाटं मेडमितः द्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मं धृणे पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यं दिव्यं तव सौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मेडमितः द्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मं धृणे पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यं दिव्यं तव सौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मेडमितः द्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मं धृणे पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यं दिव्यं तव सौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मेडमितः द्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मं धृणे पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यं दिव्यं तव सौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मेडमितः द्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मं धृणे पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं शरीरारोग्यं दिव्यं तव सौभाग्यदायकं देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलं ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मेडमितः द्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मं धृणे पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभं
शरीरारोग्यं दिव्यं तव सौभाग्यदायकम् देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलम् ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे डमितः द्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मं धृणे पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभम् शरीरारोग्यं दिव्यं तव सौभाग्यदायकम् देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलम् ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे डमितः द्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मं धृणे पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः शृणुष्व मुनिशार्दूल सूर्यस्य कवचं शुभम् शरीरारोग्यं दिव्यं तव सौभाग्यदायकम् देदीप्यमानमुकुटं स्फुरन्मकरकुण्डलम् ध्यात्वा सहस्रं किरणं स्तोत्रमेतदुदीरयेत् शिरो मे भास्करः पातु ललाटं मे डमितः द्युतिः नेत्रे दिनमणिः पातु श्रवणे वासरेश्वरः घ्राणं धर्मं धृणे पातु वदनं वेदवाहनः जिह्वां मे मानदः पातु कण्ठं मे सुरवन्दितः